कनकधारास्तोत्रम् श्रीशङ्कराचार्यकृतम्। अङ्गं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदातु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गदागदानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागर सम्भवायाः। विश्वामरेन्द्रपदविभ्रमदान क्षम् आनन्दहेतुरतिकं मधुविशोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम्। इन्दीवरोदर सहोदर मिन्दिरायाः आमीलिताक्षमधिगम्य मुता मुकुन्दम् आनन्दकन्तमनिमेष मनङ्गतन्त्रम्। आकेकरस्थितकनीनिकपक्ष्मं नेत्रं भूत्यै भवेन्मम भुजङ्ग शयाङ्गनायाः। बाह्वन्तरे मधुचितश्रितकौस्तुभेया हारावलीवहरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुतानि ललितो रसिकैढभारेः दाराधरे स्फुरति या तडितङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजि मधुमातिनि मन्मथेन। मय्यापते तदिगमन्तरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकायाः। दत्यादयानुपवनो द्रविणाम्बुधारम् अस्मिन्निकिञ्चन विहङ्गशिशौ विषन्ने। दुष्कर्मकर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयादृक् दृष्ट्या श्रीविष्टमपदं सुलभं लभन्ते। दृष्टिप्रकृष्टकमलोधरदीप्तिरिष्टा पुष्टिं कृषीष्ट मम पुष्कर विष्टरायाः। गीर्देवदेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखर वल्लभेति। सृष्टिस्थिति प्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैक गुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफल प्रसूत्यै रत्यै नमोऽस्तु रमणीय गुणानवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तम वल्लभायै। नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधि जन्मभूम्यै।
नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवाधिदयापरायै नमोऽस्ति शार्गाय धवल्लभायै नमोऽस्तु देवे भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदर वल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवाधिविरचितायै नमोऽस्तु नन्दात्मज वल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानचिपवाणि सरोरुहाक्षी त्वद्वन्दनानि तुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमां शुकगन्धमाल्ये शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्गस्तिभिः कनककुम्भमुखावशिष्टस्ववाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीम् अशेष लोकादिनाथ गृहिणी ममृदाब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम् अकिञ्चनानां प्रथमं पात्रमकृत्रिमन्दयायाः स्तुवन्ति ये स्तुतिभिरपूभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभाजिनः भवन्ति ते भुवि बुधमाविताशयाः। ॐ शान्ति शान्ति शान्तिः।